आदौ मंगलम वदामः। सरस्वती नमस्तुभ्यं वरदे कामरूपिणी विद्यारंभं करिष्यामि सिद्धिर्भवतु मे सदा। येनाक्षरसमाम्नायम् अधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। रत्नाकराधौतपदां हिमालयकिरीटिनीं ब्रह्मराजर्षिरत्नाढ्यां वन्दे भारतमातरम्। नमः सर्वेभ्यः। अद्य वयं यान्तावान्ता देशसन्धि इति विषयं स्वीकृत्य किञ्चित् विचारयामः। पूर्वं वयं सर्वे सन्धि इति पठितवन्तः, यणसन्धि गुणसन्धि एतयोः अभ्यासं वयं कृतवन्तः। तर्हि सन्धि नाम किं, कोऽपि वक्तुं शक्यते वा भवद्भिः? सन्धि सन्धि इत्युक्ते किम्? यत्र अक्षराणां सामीप्यम् अस्ति तत्र सन्धिः भवति, सन्धिकार्यं भवितुम् अर्हति। यत्र अक्षराणां सामीप्यम् अस्ति तत्र सन्धिकार्यं भवितुम् अर्हति इति सुकन्या महोदया उक्तवती। अन्य कोऽपि वक्तुम् इच्छति वा? वर्णानां परिवर्तनं भवति। वर्णानां परिवर्तनं भवति। अग्रे द्वयोपि सम्मिलित यत्र अक्षराणि प्रथमतः वयं विचारयामः, नाम सन्धि वर्णानां कार्यमस्ति वा अक्षराणां कार्यमस्ति? अक्षराणां महोदय। अक्षरवर्ण समानमेव, अतः अक्षराणां वा वर्णानां। तर्हि द्वयोः वर्णयोः मध्ये यदा सामीप्यम् अस्ति, संहिता अस्ति। संहिता इत्युक्ते किं? नाम अर्धमात्रकाल यावत् एव उच्चारणकालः अस्ति। नाम झटिति वदति। एकम् उदाहरणं ददामि। किं वदामः? न अस्ति, नास्ति, न अस्ति। यदा अहं न अधुना वदामि, न अस्ति किञ्चित् अधिक कालात् परं वदामि, न अस्ति, तर्हि नास्ति इति न भवितुमर्हति खलु। नास्ति इति अयोग्यमस्ति। नास्ति इत्युक्ते कदा भवितुमर्हति? यदा अहं झटिति वदामि नास्ति, नास्ति, न अस्ति इति तत्र अवसानं नाम गैप्, अवसानम् अर्धमात्रकाल यावत् एव अस्ति। अनुक्षणमेव अहं वदामि तदा एव सन्धि भवितुम् अर्हति। तर्हि सन्धि इत्युक्ते वर्णयोः सामीप्यं, वर्णयोः सामीप्यम् अस्ति, अनन्तरं तत्र कोऽपि नाम किमपि परिवर्तनं भवति। यदा किमपि परिवर्तनं दृश्यते तत् परिवर्तनं सन्धि इति कथ्यते। सन्धि। तर्हि यण सन्धि पठितवन्तः खलु। यण इत्युक्ते किं? यत्र यण संधि, यण यण किं भवति? यण इत्युक्ते किम्? इ इकारः, उकारः, ऋकारः, ऋकारः, ऋकारः। एतयोः परं यदा किमस्ति? स्वरः अस्ति। यकार अच् अस्ति। असवर्ण उत्तमम्, उत्तमम्। असवर्ण अच् अस्ति चेत् परिवर्तनं भवति। इकार अस्ति चेत् यण् परिवर्तय, इकार अस्ति चेत् यकारः, उकार अस्ति चेत् वकारः, रेफ लकारः। इति यणसन्धि अस्ति। गुणसन्धि इत्युक्ते किम्? गुणसन्धि। गुणसन्धि किं भवति? कदा भवति गुणसन्धि? अनिल महोदय। अ ए ओ
ए ओ ओ अकारस्य इकारस्य स्थाने एतेषां त्रयाणां वर्णानां समूहः गुण इति उच्यते। उच्यते। तदा किं भवति, कदा भवति परिवर्तनं? सुकन्या महोदय, भवती वक्तुम् इच्छति वा? महोदय, पूर्ववर्णस्य स्थाने अकारः वा आकारः वा भवति चेत् परवर्णस्य स्थाने इकारः वा एकारः वा इकारः वा उकारः वा ऋकारः वा नो चेत् ऋकारः वा अस्ति चेत् तदा ए ओ अर् अल् इति क्रमेण आगच्छति। एतेषां वर्णानाम् एतेभ्यः वर्णेभ्यः परं किमस्ति? स्वरः। अच् अच् इति वदामः। अच् अस्ति चेत् किं भवति? अकारस्य इ अस्ति चेत् ए भवति। ए भवति। उ अस्ति चेत् ओ भवति। अनन्तरं ऋकारः अस्ति चेत् अर् भवति। लुकारः अस्ति अल् भवति। अल् भवति। अत्र आदेशः किमस्ति? ए अस्ति, अत्र ए दृश्यते। ओ अस्ति, अत्र ओ दृश्यते। वस्तुतः अ अस्ति, अत्र र इति नाम प्रक्रिया वशात् आगच्छति, अत्र अ अस्ति। पुनः लुकारः अस्ति चेत् अ अस्ति। एकम् उदाहरणं भवति। हाँ, एकादेशः भवति वा? हाँ, एकादेशः। उत्तमम्। एकादेशः इत्युक्ते द्वयोः वर्णयोः स्थाने आदेशः आगच्छति। एकः एव आदेशः। अत्र यण् मध्ये एकादेशः नास्ति, अत्र केवलम् आदेशः अस्ति। अत्र यण् मध्ये आदेशः अस्ति। आदेशः इत्युक्ते किम्? इकारस्य स्थाने यकारः आगच्छति। यथा कथं भवति? अत्र एकम् उदाहरणं ददातु। अत्र यदा प्रति एक, तर्हि अत्र किं भवति? प्रत्येक। अत्र एकारः तथैव भवति। अत्र इकारात् परम् एकारः अस्ति, अतः इकारस्य स्थाने यकारः आगच्छति। एकारः तथैव भवति इत्युक्ते आदेशः अस्ति। अत्र एकादेश मध्ये किं भवति? वर्णद्वयस्य स्थाने एकः वर्णः अन्यः एकः वर्णः आगच्छति। गण ईश, गणेश। क्षम्यताम्, एकनिमिष। गण ईश, गणेश। अत्र द्वयोः वर्णयोः स्थाने, द्वयोः नाम अकारः इकारः, द्वयोः वर्णयोः स्थाने एकारः, एक एव आदेशः। द्वयोः वर्णयोः स्थाने एक एव वर्णः भवति, एकारः। अत्र एकादेशः भवति। अधुना यान्तावान्तादेशः पश्यामः। यान्तावान्तादेश संधि। स्वप्ना महोदय, लक्ष्मी महोदय, यावत् पर्यन्तं स्पष्टमस्ति वा? तर्हि यान्तावान्तादेशः इति यान्तावान्तादेशः संधि इति पश्यामः। यदि पूर्ववर्णः एकारः ओकारः ऐ ओ औ एतेषु एकः अस्ति, एतेषु एकः अस्ति, परवर्णः अच् अस्ति, परवर्णः अच् अस्ति, तर्हि आदेशः किमस्ति? एकारस्य स्थाने आदेशः अस्ति, न तु एकादेशः। अत्र किं भवति?
अच् अस्ति चेत् अत्र आदेशः भवति। अत्र आदेशः भवति किं भवति? एकारस्य स्थाने अय भवति, ओकारस्य स्थाने औ भवति, औ भवति। ऐकारस्य स्थाने आय भवति, औकारस्य स्थाने आव भवति। तर्हि पश्यतु, अय अय अव आय आव। यदि समासः कुर्मः, समासं कुर्मः चेत् किं भवति? अयवायाव अयवायाव। अत्र अयवायाव। आदेशाः किम्? आदेशाः के? अत्र अय अव आय आव। अतः अयवायाव देशः संधि, देशसन्धि इति अपि उच्यते। यान्तावान्ता देशः, यान्तावान्ता इत्युक्ते किम्? अत्र पश्यतु, आदेशः कः अस्ति? अय औ आय आव। अत्र अन्ते किं, कः वर्णः अस्ति? यकारः अस्ति, वकारः अस्ति। वकारः। तर्हि य अन्त, य अन्त, व अन्त, व अन्त, आदेशः। तर्हि अत्र किं सिद्ध्यति? यान्तावान्तादेशः। यान्त वान्तादेशः खलु? यान्त वान्तादेशः। यान्तान यान्त वान्ता यान्तवान्त। अत्र अकारः उत्तमम्। आदित्य यान्तवान्त, यान्तवान्तादेशः, आदेशः, देशः इति आदेशः। एकैकम् उदाहरणं पश्यामः। विष्णो ए। हाँ, स्वप्ना महोदय प्रयत्नं करोतु। विष्णो अधिक ए। अत्र किञ्चित् विभज्यामः। वि षकारः, नकारः, ओकारः, ओकारः अधिक ए। अत्र संधि भवितुम् अर्हति वा स्वप्ना महोदय? ओकारात् परम् एकारः अस्ति खलु? अत्र पश्यतु, ओकारात् परं यदा अस्ति चेत् अत्र किं भवति? एकैकनिमिषं। विष्णौ अस्ति, विष्णु अस्ति, विष्णुः एकः। एकनिमिषं, प्रायशः अत्र विष्णौ अस्ति, न तु विष्णु। विष्णु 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 एव सम्यक् विष्णौ महोदय। अस्ति प्रायशः अत्र न एकनिमिषं। महोदय, विष्णु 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 एव अस्ति वा? आं महोदय, आं अस्तु। महोदय। सम्यक् महोदय, अस्तु, सम्यक् एव। ओकारात् परम् एकारः अस्ति, अतः अत्र किं भवितुम् अर्हति? अस्य स्थाने किम्? औ। ओकारात् परम्, अत्र पश्यतु, ओकारात् परम् अव अस्ति खलु? एकार अस्ति चेत् औ भवति। तर्हि अत्र किं सिद्ध्यति? विष् विष् विष्णव। How did this get O plus A? How? विष्णव अधिक ए अस्ति, अत्र किं भविष्यति? विष्णवे। विष्णवे। विष्णवे, विष्णवे इति भवति। विष्णवे। सरस्वती महोदय नास्ति अद्य। स्वप्ना अग्रे किं, कस्य क्रमः अस्ति? अस्मि महोदय। अस्ति, क्षम्यतां। विलम्बेन आगतवती, अस्तु अस्तु, क्षम्यतां। नै नै अधिक एकः, नै अधिक अकः। अत्र महोदय प्रथम संधि न अवगतम्। अस्तु, अत्र यदा शब्दं विभज्यामः, नाम तस्य पृथक्करणं कुर्मः चेत् किम् अत्र सिद्ध्यति? ओकारः अस्ति खलु? विष्णु अधिक एकः ए, ओकारः अस्ति खलु अत्र? आम् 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 महोदय। विष्णु विष्णु
ओ प्लस ए अव आगच्छति। कस्य स्थाने अव आगच्छति? ओकारस्य स्थाने अव आगच्छति। ओकारस्य स्थाने एव अव आगच्छति खलु? तत्र अव प्लस् ए। अत्र किं भवितुमर्हति? अव योग ए इति भवति वा न वा? बट यू सेड ए प्लस अच्, अच् कुत्र अस्ति? ए अपि अस्ति, ओ अपि अस्ति खलु अत्र? हाँ, ओ प्लस ओ प्लस अच्। अच् इत्युक्ते स्वरवर्णाः, अकारात् आरभ्य ऋकारात् पर्यन्तम्। ओहो, अच् इत्युक्ते स्वरवर्ण। अच् इत्युक्ते स्वराः। अच् इत्युक्ते स्वराः नाम माहेश्वरसूत्राणात् वा सूत्रेभ्यः वयं प्राप्नुमः अच् इत्युक्ते। सरस्वती महोदय, नै योग अकः। नकारः योग ऐकारः अधिक अकारः कः? ऐ कथम् अत्र आगच्छति? ऐ कथं टङ्कनं करणीयम्? ऐ इत्युक्ते AI ऐ, क्षम्यताम्, ऐ अकारः कः? तर्हि अत्र किं भवति? ऐ योग आय् भवति। किं भवति अत्र? सो नायकः अत्र किं भवति? इन् आय् कः किं सिद्ध्यति रूपं? नायकः। लक्ष्मी, कस्य क्रमः अस्ति अग्रे? मम क्रमः। कार्तिक महोदय, भवान् स्वीकरोतु। देवतायै योग अर्पणम्। द योजनम् ए योजनम् अत्र किं भवति? ऐ अस्ति, ऐ अस्ति, ऐ योजनम् अ। अत्र किं सिद्ध्यति? ऐ स्थाने आय् आगच्छति। देवतायार्पणम् भविष्यति। देवतायाय अर्पणम्। अत्र अन्ततो गत्वा किं रूपं सिद्ध्यति? देवतायर्पणम्। महोदय, तत्र देवताय प्लस् आय् खलु? देवतायाय योग्यं वा? देवतायार्पणम्। आम् महोदय। महोदय योग्यमस्ति। देवतायाय देवतायार्पणम्। अग्रे प्रातःकाले उत्थानम्। मम अवसरः महोदय। करोतु महोदय। प्रातःकाल ए प्लस् उ आगच्छति महोदय। तत्र आदेशः ये स्थाने ऐ प्लस् उ। ऐ न तु आय्। ए अस्ति खलु, ऐ नास्ति, ऐ अस्ति। तर्हि प्रातःकाले उत्थानम्। प्रातःकाल अत्र प्रातःकाल उत्थानम्। उत्थानम्
इति अत्र प्रातःकालयुत्थानं काल कालयु यु युत्थानं युत्थानं थानं कालयुत्थानं योग्यं वा इति अग्रे सुखे अनिच्छा सुखे अनिच्छा अत्र किं भवति सुख ख एकारात् परं अकारः एकारात् परं स्वरवर्णः अच्वर्णः अतः एकारस्य स्थाने अय इति आदेशः सुखयनिच्छा किं भवति सुख सुख युनिच्छा नि इच्छा सुखयनिच्छा अत्र औ अस्ति अत्र करोतु कस्य क्रमः अस्ति अग्रे सुकन्या महोदया वा गीता महोदय मम क्रमः करोतु औकारः प्लस आकारः आब् आगच्छति आय आगच्छति महोदय आव् आव् आव क्षम्यताम् आव आगच्छति अभ्यागता अवगतौ गता वा गतौ वागतौ अभ्यागता वा गतौ सुकन्या महोदय भवती स्वीकरोतु श्रुते अनिल महोदय न कृतवान् इति अनिल चिन्तयामि। महोदय न कृतवान् क्षम्यताम् अनिल महोदय भवान् स्वीकरोतु श्रुते प्लस अस्मिन् श्रुत ए प्लस अ अस्मिन् so a becomes a becomes ay so श्रुतयस्मिन् श्रुतयस्मिन् गृहे अस्ति गृहे आसीत् क्षम्यतां गृहे आसीत् आय अय अस्ति तर्हि किं भवति गृहयासीत् गृहयासीत् स्वप्ना महोदय भवती स्वीकरोतु जनौ आहूतौ महोदय मम अवसरः ओ क्षम्यताम् अहं न दृष्टः अखिला महोदय भवती स्वीकरोतु जनौ आहूतौ औकारस्य स्थाने आव् भविष्यति जनावाहुतौ जनावाहुतौ उत्तमम् हर अधिक ए अधुना एकनिमेष एकवारं पश्यामः अखिला महोदया प्रिया तो हाँ जया महोदय अपि अस्ति अत्र जया महोदय भवती स्वीकरोतु हरे योग एकारः स्वीकरोतु अत्र किं रूपं सिद्ध्यति अत्र अजय महोदय अनम्यूट कृत्वा वदतु जय महोदय Hello? हाँ अधुना श्रूयते Hello? हाँ अधुना श्रूयते महोदय वदतु Okay. What is that example? हर अधिक ये Hare plus A. हरे अधिक ए हाँ A. Har plus A. A plus A. E. Haraye, right? हाँ I. Becomes I. एकारात् परम एकार एव अस्ति हाँ एकारात् परम स्वरः अस्ति एकारात् परम स्वरः अस्ति अतः किं भवति हाँ पूर्वस्मिन् एकारस्य पूर्वस्य एकारस्य स्थाने अय इति आदेशः I. तर्हि किं भवति हरये Haraye. हरये एतदपि करोतु जया महोदय तस्यै अस्तु तस्यै अस्तु I plus akar.
That is I. It becomes I. ऐकारस्य परम आय आय भवति तर्हि किं भवति तस्यायस्तु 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 यदा तस्मै अस्तु अस्ति चेत् किं भवति तस्मै अत्र किं भविष्यति अत्र जया महोदय तस्मै प्लस अत्र I plus I is I. तस्म्यास्तु तस्मायत्र उत्तमं देवौ इति स्वप्ना महोदय भवती स्वीकरोतु अधुना देवौ इति राजश्री महोदय राजश्री महोदय अपि योजिता वा अधुना क्षम्यतां सा आसीत् एव राजश्री महोदय भवती स्वीकरोतु देवौ can you show the previous one before hare hare plus जनौ आहुतौ आम् धन्यवाद औकारात् परम् इकारः अतः यान्तावान्तादेशः भवितुम् अर्हति तर्हि किं भवति आदेशः अत्र देवाविति देवाविति उत्तमम् करोतु राजश्री महोदय भवती एव करोतु कटे उपविशति एकारस्य स्थाने ऐकारः कट्युपविशति कट कटयुपविशति उत्तमम् प्रभाते उत्तिष्ठति स्वप्ना महोदय प्रभाते उत्तिष्ठति I didn't understand that. Kate plus upavishati. How does it become katayu? कटयु अत्र एकारः अस्ति वा नास्ति So ekarat I एकारस्य स्थाने अय आगच्छति वा अय तर्हि अत्र किं भवति I okay अधिक उपविशति एतदस्ति अत्र एतादृशः अधुना करोतु भवती प्रभाते उत्तिष्ठति प्रभाते युत्तिष्ठति प्रभातयुत्तिष्ठति लेखन समय एतत् सर्वम् आवश्यकमस्ति सम्भाषण समय नास्ति परञ्च लेखन समय अस्ति भवति प्रभातयुत्तिष्ठति स्थूलौ एतौ सरस्वती महोदय स्थूलौ एतौ स्थूलावेतौ उत्तमम् अधुना पृथक् कुर्वन्तु एतस्य तावे कदा इति सन्धिकार्यं कृतमस्ति अत्र किं करणीयमस्ति विभजनं करणीयमस्ति तावे कदा You want me to say महोदय भवती आरम्भं करोतु चिन्ता नास्ति तावे कदा ताव अधिक एकदा आव so you can put takara आव एकदा अधिक एकदा आव इत्युक्ते
Au plus A should come. So au. आव् So इत्युक्ते tau plus आव् tau कदा भवति औकारात् परं A. Any but because of A is there ekada. So एकदा तर्हि अत्र so किं भवति? tau अधिक ekada. तौ अधिक एकदा तौ तौ एकदा तौ न अधिक तौ एकदा. उत्तमं स्वीकरोतु। अग्रे कस्य क्रमः अस्ति? पुत्राविति। अनिल महोदय भवान् स्वीकरोतु। पुत्राविति। पुत्राविति हा, पुत्र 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 प्लस आव प्लस इति पुत्र आव इति पुत्र प्लस औ प्लस इति पुत्रौ इति पुत्रौ इति। उत्तमम्। अग्रे गुरावुत्साह। गुर आव उत्साह गुरौ गुण उत्साह हाँ, गुरौ गुरौ उत्साह। उत्तमं। नराबुदारौ। हाँ, लक्ष्मी महोदय भवती स्वीकरोतु। नराबुदारौ। उदारौ खलु महोदय वा आं महोदय नरा उदारौ क्षम्यतां। नराबुदारौ। नरा उदारौ हाँ, नराबुदारौ। लक्ष्मी महोदय। महोदय नरौ उदारौ हाँ, उत्तमं। नरौ नरौ उदारौ उदारौ। आव् आगच्छति आव् आगच्छति। आव् अस्ति अतः उदारौ। आव् इति आदेशः अस्ति, अतः तस्य स्थाने औ आसीत् खलु सन्धिकार्यात् पूर्वम्, अतः नरौ उदारौ इति रूपं सिद्ध्यति। करावेतौ। अग्रे कस्य क्रमः अस्ति? गीता महोदय अस्ति वा? मम क्रमः करावेतौ। करौ एतौ। उत्तमं। करौ एतौ। सुकन्या महोदय भवती स्वीकरोतु। बालकावगतौ। बालक आव आगतौ अतः बालकौ आगतौ। बालकौ आगतौ। उत्तमम्। अखिला महोदय भवती करोतु। तस्या इदम् आयि भवति तस्यै प्लस् इदम्। तस्यै इदम्। उत्तमम्। तस्यै इदम्। अधुना का अस्ति तत्र? नारायणी राजश्री महोदय क्षम्यतां भवती करोतु। हरावागते। हरा आव हरौ आगते हरा आव हरौ आगते हरौ आगते। अस्तु, तत्र हरौ आगतौ इति भविष्यति। हाँ, जया महोदय भवती स्वीकरोतु। चतुरावुत्साहिनौ। चतुरा उत्साहिनौ आ प्लस तत्र आव् इति आदेशः दृश्यते वा कुत्रापि? चित्रा उत्साहिनौ. Av, yeah. Av is Av plus A. Right. Chaturau utsahinau. चतुरौ उत्साहिनौ। Utsahinau. चतुरौ Utsahinau. उत्साह O plus A.
हिनो अग्रे तस्या ये तस्यै Can you scroll more there? I can't see the word. अग्रे कस्य क्रमः अस्ति अधुना No, I can't see the word. Can you? अधुना दृश्यते वा? Okay. Yeah. न दृश्यते. न दृश्यते अस्तु अधुना कः स्वीकरोति? स्वप्ना महोदय भवती स्वीकरोतु एतत् अन्तिमं शब्दं स्वीकरोतु तस्या ये तस्यै तस्या ये तस्यै स्वप्ना महोदय आम् तस्याये तस्यै तस्या ये तस्यै so tasyaye is I, ye I, tasyai, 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 no, tasyai, tasyai, okay, tasyai, तस्यै एक तस्यै यान्तावान्तादेश संधे संधौ एकः अपरः अपि विषयः अस्ति अत्र एक इतोपि एकः विषयः अस्ति पश्यतु यान्तावान्तादेश संधौ अंतर्भूतः विषयः यकारादि प्रत्ययः अस्ति अत्र लिखामि यकार आदि यस्य आदौ यकारः अस्ति यस्य प्रत्ययस्य आदि यकारः अस्ति यकारादि प्रत्यये परे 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 इत्युक्ते परम अग्रे अपि परे अपि ओकार औकारस्य क्रमशः अव आव इति आदेशो भवति इति किं वदति ओकारः अस्ति वा औकारः अस्ति तस्मात् परं यदा यकार प्रत्ययः अस्ति यकार आदि प्रत्ययः अस्ति चेत् ओकारस्य वा औकारस्य किं भवति क्रमशः अव आव भवति तर्हि यकारादि प्रत्ययाः बहवः सन्ति अत्र यम इति एकः प्रत्ययः अस्ति आदौ गो अस्ति एकनिमिषम् गो इति शब्दः अस्ति गो अत्र यम इति प्रत्ययः अस्ति अत्र अस्य विभजनं कुर्मः चेत् किं सिद्ध्यति गकारः ओ यम ओकारात् परं यकारादि यकार आदि यस्य आदि यकारः यकारादि प्रत्ययः अस्ति यम तर्हि अत्र किं भवति ओकारस्य स्थाने अव भवति
अधिक यम गव्यम गव्यम इति सिद्ध्यति गव्यम इति सिद्ध्यति Mahodaya, can you scroll up little? I just want to write it. oh this way Okay, thank you. एतां सञ्चिकाम् अहं गणे अस्माकं सिग्नल गणे वा क्लासरूम मध्ये अहं प्रेषयिष्यामि महोदय मा लिखतु चिन्ता नास्ति आई विल शेयर दिस इन द either in the signal group or in the classroom महोदय अहं न अवगच्छामि क्रमशः किमर्थम् अस्ति क्रमशः इत्युक्ते रिस्पेक्टिवली ओकार अस्ति चेत् अव उकार अस्ति चेत् आव इति क्रमशः क्रमशः इत्युक्ते रिस्पेक्टिवली इति उच्यते खलु आङ्ग्लभाषायां ओकारस्य स्थाने अव इति आदेशः औकारस्य स्थाने आव कदा यदा स्वरः अस्ति चेत् तु अस्ति एव परञ्च यदा यकारादि प्रत्ययः अस्ति तथापि तत्र यान्तावान्तादेशसन्धि भवितुम् अर्हति इति एकः विषयः अपरः एकः विषयः अस्ति अत्र इति पश्यन्तु महोदय गव्यम अपि यान्तवान्तसन्धि अस्ति आम् यान्तावान्तसन्धि सन्धौ अन्तर्भूतः अस्तु किमर्थम् इत्युक्ते इति ओकारस्य स्थाने अव इति आदेशः आगच्छति यकारादि प्रत्ययः अस्ति खलु अतः नाम ओकार औकारस्य एव कार्यम् अधुना अत्र प्रचलति परञ्च अत्र निमित्तं किमस्ति निमित्तम् अच्वर्ण वा स्वर नास्ति निमित्तं किमस्ति यकारादि प्रत्ययः निमित्तम् अस्ति इति निमित्तम् अस्ति अत्र इतोपि एकः विषयः अस्ति अत्र पदान्ते अय आय अव आव एते वर्तन्ते चेत् विकल्पेन यकार वकारयोः लोपः भवति विकल्पेन अधुना पश्यामः इति वयं दृष्टवन्तः खलु अत्र कस्मै इदं तर्हि ऐकारात् परं स्वरवर्णः आय इति आदेशः कस्माय इदम् इति रूपं सिद्ध्यति नाम द्वितीयं सोपानं कस्माय इदम् इति आगच्छति अत्र यकारस्य विकल्पेन लोपः भवति विकल्पेन लोपः भवति तर्हि अत्र रूपद्वयं सिद्ध्यति कस्मा इदम् इति एकं रूपं द्वितीयं रूपम् अस्ति कस्मायिदम् विकल्पेन यकारस्य लोपः भवति विकल्पेन न अवगतं महोदय अस्तु पुनः एकवारं वदामि अत्र अस्तु एतस्यै एकनिमेषः अत्र किञ्चित् न लेखितुं शक्नोमि अनिल महोदय अत्र एतस्मै इदम् अत्र प्रथमं यत् वयं सर्वे पठितवन्तः अधुना आरम्भे तस्मात् अत्र किं सिद्ध्यति एतस्म प्लस अव प्लस अय प्लस इदम सो एतस्मैदम् एतस्म अत्र किम् आगच्छति आय आगच्छति खलु ऐकारात् परम् इकारः अस्ति आय अत्र किम् इदम्
तर्हि अन्ततो गत्वा रूपं किं सिद्ध्यति अत्र अनिल महोदय? एतस्माइदम् एतस्मा मयिदम् इदम् एतस्मा इदम्। अधुना अधुना सूत्रं किं वदति? आय यत्र यकारः वा वकारः अस्ति तत्र विकल्पेन तस्य लोपः भवति। लोपः इत्युक्ते अदर्शनम्। तर्हि अत्र इतोपि एकं रूपं भवितुम् अर्हति। किं किं तत् रूपम्? एतस्मा यकारस्य लोपः भवति इदम्। एतस्मा इदम्। Akara plus ikara is ikara. एतस्मा इदम् एतस्मा इदम् इति रूपं सिद्ध्यति। द्वितीयं विकल्पेन रूपं सिद्ध्यति। एतत् रूपं विकल्पेन अस्ति। इट इज ऑप्शनल, इट इज नॉट कंपल्सरी। So अत्र सप्तद्वयोः अस्ति। हाँ एतस्मात् अत्र द्वे रूपे सिद्ध्यति। द्वे रूपे समाधान रूपेण अत्र सिद्ध्यति सिद्ध्यत क्षम्यताम्। In the second case, then we'll put the thing as two separate words. Etasma idam, two separate words. Etasma idam. महोदय एकः प्रश्नः अस्ति। Kasma idam. How would I know I should not do guna sandhi there? Because it is a and e, right? हाँ उत्तमम्। अत्र यदा लोपः भवति तत्र पुनः गणक सन्धिकार्यं न भवितुं तत्र न भवति सन्धिकार्यं। यदि यकारस्य लोपः भवति वा वकारस्य लोपः भवति तत्र पुनः एकवारं सन्धिकार्यं भवितुं न अर्हति। You cannot do सन्धिकार्यं once more over there. But if somebody gives me two words like kasma adikam idam, I could have just done guna sandhi there, right? Kasma is not a word, right? Kasma is the result. Kasma is the result of kasmai adik idam. Kasmai adike sandhikaryam kartum shaknumah. Okay. अत्र सन्धिकार्यं कृतं, अत्र सन्धिकार्यं कृत्वा इदं रूपं सिद्ध्यति खलु। इदं रूपं समाधानं रूपेण सिद्ध्यति खलु। अवगतम्। अधुना महोदय एक प्रश्नः अस्ति। वदतु महोदय। यदि वाक्यमध्ये इदं पश्यामः, यदि वयं एतत् पश्यामः चेत् एतस्मा इदं वाक्यमध्ये अस्ति। तत्र गुणसन्धि भविष्यति किल। आ योजनम् इ तत्र इकारस्य स्थाने अस्तु न भविष्यति। एतस्मा इदम् इति किं वदामः, समाधानम् अस्ति खलु। समाधानं भविष्यति। सदा अन्ते आ एव पूर्वपदस्य अन्ते केवल आ भविष्यति। बालकः क्रीडति एतस्मै इदं उपायनं ददातु। अत्र किं भवति? बालकः क्रीडति एतस्माइदं बालकः क्रीडति अत्र किं भवति? एतस्मा इदम् उपायनं ददातु।
कोऽपि अन्य सन्धिः न भविष्यति तत्र। हाँ, अस्मात् संधि कार्यात् परम इतोपि संधि न भवितुमर्हति. You cannot do the sandhi once again. Mahodaya, so in this sentence, बालकः क्रीडति एतस्मै इदम् उपायनं ददातु. एतत् वाक्य अपि सम्यक् एव. एतदपि सम्यक् अस्ति. हाँ. अत्रापि सम्यक्. So basically we can write a sentence without the sandhi also. Yeah, we can write a sentence. हाँ. So now when we did sandhi, it became etasma idam upayanam dadatu. So now how do we know that it is with sandhi or without sandhi already? एतस्मा इदं तु वित् सन्धि अस्ति. एतस्मा अत्र केवलम् एतस्मा यदि वयं पदं स्वीकुर्मः चेत् अत्र कोऽपि अर्थः अस्ति वा? अत्र ओन्ली एतस्मा न. महोदय, नूतनशब्दः अस्ति. We don't know. I mean, I don't understand the meaning of it. तादृश शब्दम् अस्ति चेत् वयं कर्तुं शक्यते. तदा भवति चेत् तत्तु नाम it has to be taken in the context. Only then, for example, like Anil Mohoday just now said, अत्र आगच्छति, बालकः अत्र आगच्छति, बालकः अत्र आगच्छति. So I can write this in one word. I can say balako, balakotra tra gachati. I can say this. I can write like this. Balakah atra gachati. Or I can just put the first thing. That's it. So basically. So Anilji, what you are saying is whether I can write this or this. Both of them are okay. You can say both. Yeah, that's why I had a doubt that it is already sandhi or not sandhi. So here, what we need to understand is we need to have a basic vocabulary to make sure that the word makes sense or not. So basically this makes sense when you're reading a very old text or when you're reading some kavyam, say maybe a Meghdhutam or a Raghuvamsham. So there you will very frequently find such words. You may find such words in the kavyam. So when you have to understand the meaning, you need to have this background. In our colloquial Sanskrit, you may not use this. You may choose not to use all of this. Yeah, but when you are learning something, say a kavyam, then you know. धन्यवाद. ते आगताः. अधुना विपरीत क्रमेण गच्छामः. अखिला महोदय भवती स्वीकरोतु. ते आगताः. ते आगताः. एकारस्य स्थाने ऐ भवति. तया गताः. तया गताः. विकल्पेन इतोपि एकं रूपं सिद्ध्यति. त आगताः. त आगताः. उत्तमं. त आगताः इति विकल्पेन भवति. साधो अत्र. अधुना राजश्री महोदय भवती स्वीकरोतु. साधो अत्र. ओकारस्य स्थाने अव्. साधवत्र. ओकारस्य स्थाने किम् अस्ति? अव्. साधवत्र. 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 अव् आगच्छति.
अव आगच्छति, क्षम्यताम्। साधवत्र साधवत्र विकल्पेन अत्र किम् आगच्छति? वकारस्य लोपः भवति चेत् किं भवति? साध अत्र साध अत्र अत्र इति विकल्पेन भवति। साध अत्र, साधवत्र। राजश्री महोदय जाता, अधुना का अस्ति अत्र विपरीतक्रमेण? जया महोदय भवती स्वीकरोतु एतत्। तौ उभौ तौ उभौ तौ स्थाने आव् आव् भवति। तावभौ तावभौ तावुभौ इति भवति खलु? तावुभौ। विकल्पेन द्वितीयं रूपं किम् अस्ति अत्र? तावुभौ तावुभौ अधुना अहम् अत्र दर्शयामि। तकारः अधिक आव् अधिक उभौ। अत्र विकल्पेन लोपः भवति। वकारस्य लोपः भवति चेत् किं सिद्ध्यति अत्र? ता उभौ ता उभौ, ता उभौ इति रूपम् आगच्छति। अत्र महोदय साध अत्र, साधो अत्र विकल्परूप साध अत्र अस्ति। साध अत्र तत्र सवर्णदीर्घसन्धि पुनः न भविष्यति? न न पुनः सन्धिकार्यं न भवति। साधात्र इति न सिद्ध्यति, तथा न भवति। साध अत्र तथैव लेखनीयं। साध अत्र। महोदय एकः प्रश्नः अस्ति। इदानीं तया गताः इति पश्यामः चेत् तद् पृथक् कुर्मः। तया प्लस् आगताः इति अपि कर्तुं शक्नुमः वा? दीर्घसन्धि आ प्लस् आ, सवर्ण दीर्घसन्धि वा? आम्। तया ते प्लस् आगताः इति तया गताः, तया प्लस् आगताः इति अपि तया गताः वा? तया गताः, तया आगताः, तया आगताः, तया आगताः इति तस्य को अर्थः? तया आगताः। आम् आम्, अर्थम् अस्ति। अस्तु। तया पाठशालाः आगताः। कर्मणि प्रयोगे भवति। कर्मणे भवितुमर्हति। तया आगताः। तया आगता अस्ति परन्तु अर्थः भिन्नः भवति खलु? अर्थः भिन्नः भवति। तया आगता, तया आगता इति भविष्यति महोदय। तया पाठशाला आगतं, तया आगतम्, आगताः, तया पाठशालाः आगताः इति भवितुम् अर्हति खलु? पाठशालाः अस्ति चेत् आगताः इति भवितुम् अर्हति। इति अपि लेखितुं शक्नुमः। पाठशाला, पाठशालाः तया आगताः, तया आगताः। तर्हि अत्र किं भवति? पाठशाला, पाठशालाः तया गताः इति अपि भवितुम् अर्हति। महोदय, यदि तया गताः शब्दः अस्ति चेत् कथं पृथक् कुर्मः? यान्तवान् तादृशसन्धि वा सवर्णदीर्घसन्धि वा? अधुना तथा पश्यामः। यदा तया आगताः इति वाक्यं दत्तमस्ति, पाठशालाः तया गताः इति वाक्यं दत्तमस्ति, तर्हि अधुना अर्थं पश्यामः। यदि पाठशालाः ते आगताः
ते आगताः इति वाक्यं योग्यमस्ति वा? महोदय, यत्र मीन् लैक् परीक्षायां तु केवलं शब्दमेकं ते द्रक्ष्यन्ति खलु. They give 10 words and do split, right? तत्र तयागताः इति शब्दः अस्ति चेत् कथं कुर्मः? तर्हि तथं तत्र यान्तावान्तादेश एवं करणीयः, यान्तावान्तादेश सन्धि एव करणीयः. अस्तु महोदय. So in this context, tayagataha, pathashalaha, tayagataha. It makes sense, right? Pathashalaha, tayagataha. Parancha pathashalaha te agataha iti artha bhavitum arhati va. Pathashalaha te agataha. So it doesn't make sense, right? So it has to be tayagataha. Tayagataha. So it will depend on the context, how we break it up. यदा यकार वकार लोपसन्धिः अस्ति चेत् तत्र अवसानम् अस्ति खलु. अवसानम् अस्ति, उत्तमं. तत्र गैप् अस्ति, तत्र गैप् अवसानम् अस्ति, अवगन्तुं शक्नुमः. अवगन्तुं शक्नुमः. पश्यतु अत्र अवसानम् इत्युक्ते गैप्. गैप् अस्तु. ता उभौ अत्र अवसानम् अस्ति वा नास्ति? ता उभौ. अग्रे ये इह कः करोति? जय महोदय भवती स्वीकरोतु. ये इह भवती एव कृतवती खलु तयागताः. मम अवसरः भवती करोतु. ये इह यैः नो चेत् य इह. एकनिमिष अहं किञ्चित् शनै शनै करोमि. अधुना किं रूपं सिद्ध्यति अत्र? य आय इह. अय, क्षम्यताम्, अय इह. अय इह. एन किम्, अनेन किं सिद्ध्यति? यैः विकल्पेन किं भवति? य अवसानम् इह. अवसानम् इह. उत्तमम्. य इह. एतौ आह्वयः. आह्वय. एतौ आह्वय. एतौ आह्वय. एतौ आह्वय त्वम् इति रूपम्. एतौ आह्वय इति स्वीकरोतु. अधुना कस्य क्रमः अस्ति? गीता महोदय भवती स्वीकरोतु. आं महोदय. ए प्लस त प्लस औ प्लस आहय. एतावाह्वय. तर्हि अत्र किं भवति? तक औकारस्य स्थाने किं भवति? आव्. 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 तर्हि किं भवति? एतावाह्वय. एतावाह्वय इति एकं रूपमस्ति. यदि लोपः भवति चेत् किम्? एता आहय. एता आवय. एता आवय इति रूपं भवति. तस्मै अस्तु. अग्रे कस्य क्रमः अस्ति अधुना? लक्ष्मी महोदय भवती स्वीकरोतु. लक्ष्मी अस्ति खलु? तस्मै अस्तु. तस्मायास्तु. तस्मा. ऐ स्थाने आय. आय. तस्माय. तस्माय य प्लस अस्तु. विकल्पेन तस्मा अस्तु.
तस्मा अस्तु उत्तमम् तस्मा अस्तु। महोदय तस्मा यास्तु न अस्ति आय अस्ति खलु आय् अनन्तरम् अस्तु अपि अस्ति अतः अत्र यकार अस्तु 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 खलु अग्रे गोएषणा ओ क्षम्यताम् गो एषणा कस्य क्रमः अस्ति अधुना कार्तिक महोदय वा करोतु गो एषणा ग ओ स्थाने अव आगच्छति गवेषणा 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 अत्र अस्ति वा विकल्पः ग एषणा गवेषणा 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 ग एषणा कथं महोदय गो पदं वा गो इति गो एषणा पदं नास्ति पदान्ते एव लोपः भवति पदान्ते अस्ति चेदेव लोपः भवति पदान्त नास्ति चेत् अक्षरम् एव भविष्यति चेत् अत्र तस्मै एकं पदम् अस्ति खलु पृथक् पदम् अस्ति अस्तु इति अपि पृथक् पदम् अस्ति खलु अतः तत्र भवति अत्र गो गोः इति भवति गो गो एषणा गवेषणा गौ यदि गौ भविष्यति चेत् तदा भविष्यति वा यदा अत्र अस्ति गौ न महोदय गौः एव खलु गौः एव पदं खलु गौः गौः पदं गौः गावः हे गौः महोदय कार्तिक महोदय अत्र गौ इति विकल्पेन अत्र गौ भवितुमर्हति परञ्च पृथक् पदं नास्ति अत्र एषणा प्रातिपदिकमेव अस्ति एषणा अत्र किं भवति गावेषणा गावेषणा अस्तु पूर्णपदं नास्ति चेत् तदा पूर्णपदं भवेत् अवसानं न भविष्यति ओके अस्तु अग्रे कस्य क्रमः अस्ति करोतु अनिल महोदय कृते अह I'm just trying to understand the previous one. Go. महोदय अत्र विकल्परूपं न आगच्छति वा विकल्परूपं न आगच्छति किमर्थं न आगच्छति अत्र पृथक् पदं नास्ति खलु नाम गो एषणा नाम यथा वयं कुर्मः हरे ए इति पृथक् अस्ति वा नास्ति अतः हरये इति रूपं सिद्ध्यति हरये why did we get this haraye we are trying to do the fourth case or the chaturthi vibhakti of the word hari so vyakarana there is lot of prakriya in one of the steps you are getting this this sentence that is why finally we are getting this rupam haraye so can this be an independent sentence no this cannot be an independent sentence this is one of the steps to derive the chaturthi vibhaktehe rupam so can this be a sentence no this cannot be a sentence similarly can this be a sentence go eshana because go is not a separate padam so go eshana will always be gaveshana it will vikalpena ga ve eshana iti na bhavati ga eshana iti na bhavati so similarly tasmai astu is tasmai an independent word itself tasmai dadatu tasmai asti khalu
अस्तु इति अपि रूपम् अस्ति, रूपम् तस्मै अस्ति। अस्तु. So here it is vikalpena, you can do. Similarly अत्र अपि एतौ आवय, एतौ आवय. Okay, so in that case, the gau plus eshana, that will have vikalpa, right? Ga plus eshana. No, Because gau is a padam. so where is gau a padam? Gau is a word, right? So अत्र रूपं किम् अस्ति? गौः विसर्ग अस्ति, then only it's a word. प्रातिपदिकमेव गौ. गोः गोः. गोः अस्ति. गोः गावौ गावः. न महोदय, गौः गावौ गावः. गौः. गोः षष्ठी विभक्ति, पंचमी षष्ठी. गौः गावौ गावः. गवां क्षम्यतां. गाम. गां गावौ गाः. गवा गोभ्यां गोभिः. गवे गोभ्यां गोभ्यः. गोः गोभ्यां गोभ्यः. गोः गोभ्यां गोभ्यः. गोः गवोः गवां. गवां. गवी गवी गवोः. गवी गवोः गोषु. Okay, then what is this go, Mahodaya? Go? प्रातिपदिकम. No, pratipadikam is gau. न गो प्रातिपदिकम. गौ न. गो एषणा. So this will come from. Then gau Is it plus an internal sandhi kind of a This is an internal word. So we can say goho. So then gau plus eshana is incorrect. We can't do sandhi there then. No, we just took that as an example. It's we can use it just as an example to As learn an example this. only we have taken. We can use. So this Because will be it's not- go eshana will be an intermediate step of a different word. This is an intermediate step. Go eshana. महोदय, अत्र यदि गौः योजना एषणा अस्ति. So this step can be before this. So we can say goho eshana. Does this make sense? तत्र विसर्गसन्धिः भवति खलु? विसर्गसन्धिः भविष्यति. न महोदय, तत् सन्धि एव नास्ति, तत् समासम् अस्ति. गोः एषण गवेषण. समासे मध्ये अपि सन्धि भवति भगिनि. समासे मध्ये अपि सन्धि भवति. So we can get this, no? So this can work out like this. Goho eshana, go eshana, gaveshana. Same with gauhu plus eshana. Why is there a visarga sandhi we are doing here? Visargasya lopa atra gaveshana. So then plus eshana. But you said after one sandhi we should not do another sandhi. No, only for that. Yanta vanta desha I am telling. When there is a yakarasya lop, you can't do another sandhi. That is the rule. Okay. So now let's take this. Goho. What did we say? Goho nahi, gau. Sorry. Gau eshana. Gauhu. Gauhu eshana. Eshana. Puna atra there will be visarga sandhi. Gauhu eshana. So what will we get here? Gaveshana bhavishyati. Gaveshana. Gaveshana. एषण इत्युक्ते किम्? एषण इत्युक्ते to search, I think. Gaveshana. I think so. I am not very sure about that. अत्र भवति वा गावेषणा? गौ गोहो एषणा, गौ एषणा. Actually, this word will not have any meaning, boss. Gauhu eshana iti na bhavati. Goho eshana iti eva yogyam.
So you can say Gauhu Eshana. Intermediate step we can get Goho Eshana. Goho Eshana. So if you want to have some meaning to that word, Goho Eshana, Gaveshana. तत्र समासः भविष्यति तत् समासे तु नित्यं भवति एव. Ashana is probing. Ashana request. Is like requesting Mahoday. or desire or something like that. इच्छति वा? महोदय गवेषणा इत्युक्ते गवेषणम् इत्युक्ते टु सर्च. गवेषणं करोति. कस्यचित् वस्तोः गवेषणं करोति. तत् पृथक् शब्दः अस्ति गवेषणं. गवेषणं. Then how can it be goho eshana? It can be. It can be definitely. They can be two different words. Yeah? Same word with two different meanings. तत्र एक एव शब्दः अस्ति परञ्च तस्य अर्थद्वयं भवितुम् अर्हति वा न वा अत्र? बालकः वस्तु गवेषति. बालकः वस्तु गवेषणं वस्तुनः गवेषणं करोति. गवेषते. गीता महोदय अत्र कुत्र अस्ति सम्भ्रमः? महोदय actually I mean like the sandhi we have done is correct Mahodaya, but goho eshanam bhavitum arhati iti aham I mean like I'm not ready to agree with that Mahodaya. I have still doubt in that. So I want to understand what is your doubt. Goho eshana na bhavati Mahodaya, because gaveshana is in itself is a single word. So you are saying this is not correct. Goho eshana is not correct Mahodaya. I mean like I mean if it is right, then there must be some meaning for eshana. Okay. There must be some meaning for eshana, then only you can make goho eshana. Okay, we'll find out. See, why did we come to this? Why did we say it is goho eshana? Because this was the word given to us. So what we said, this is an intermediate step of probably some other thing. Satyam khalu? This is an intermediate step of a previous step where it makes sense. Go eshana. So probably this could be that sentence. This is what we are saying. Probably goho eshana could be the one from where we can derive the next step as go eshana. Ataha gaveshana. Mahodaya, if it is a go eshana, gaveshana na bhavi. I mean, like it cannot be done. Gaveshana. It's just you can read it as a go eshana only. No, not the gaveshana. Why? Already we have done goho eshana sandhi. Etra I mean like visargasya lopaha bhavata tatra. So that is go eshana. It cannot be again gaveshana. If it is a gaveshana, tasya prithak bhavati. I mean like go eshana, not the dot. Go plus eshana, gaveshana. एक निमिष.
क्षम्यतां महोदय, तत्र एका नाम प्रथमं सन्धिकार्यं कृत्वा द्वितीयं सन्धिकार्यं न भवितुम् अर्हति इति नियमः सर्वत्र नास्ति महोदय। तत्र यत्र यकारस्य लोपः अस्ति वा अन्यस्मिन् एकस्मिन् स्थाने अपि अस्ति यत्र किं वदामः यत्र सन्धिकार्यं भवति परञ्च न, एकनिमिषं दर्शयामि अत्र। So this rule that there can be no other sandhikaryam, further sandhikaryam, this is there for yakarasya lopaha. So wherever there is lopaha, here we will not have fresh sandhikaryam coming in. Atra. But there is definitely a rule where you, I mean, like where in Sanskritam, yatra the word followed by swara, definitely that should be I mean, like there should I mean, like we should pronounce it making sandhi with na to go yeshana. In script there won't be anywhere go yeshana. If it is go yeshana, you should, I mean, like it is what do you call, it's not then go ho yeshana. So this is what I'm saying. This could be a probable sentence from where we are deriving go yeshana. It may not be so. It may not be so also. I'm just saying it could be a sentence. So what you are saying is goho eshana is incorrect, right? Yeah, goho eshana is correct, and go whatever you wrote in the thick letters go eshana, it could be. But if they are not related. Like but they are not related. No, if it is go yeshana, then you cannot read it as you cannot make it as a gaveshana. Why? If it is goho eshana. Yes, Mohoday. Goho eshana, and it's not gaveshana at all. Because you are saying there's one sandhikaryam which is already done over there. One sandhikaryam, because goho yatra lopa bhavati khalu. Mohoday, that is what I mean, like in some script they have given go eshana, then it's already there, sandhikaryam tatra already abhavat. Tadarthameva they have given go eshana, like the other things. And you cannot read it as a gaveshana, or you can think it as they might have forgotten. We can write it as a gaveshana also. No, you cannot do that. Yeah, that is. Why Bhagini? Bhagini, that is what I am telling Bhagini. Yatra padam I mean, like followed by swara varnaha tatra in Sanskritam. Yeah, what Gita Mohoday is saying, it makes sense. For example, let us do this. I mean, like they write the actually, I think that rule that we can't do sandhi again will be applicable here because there is already a lopa. Mohoday, usually you can, I mean, like you can observe tatha eva, I mean, like often they write it as tathaiva only. Not necessary, Bhagini. Chanting is different from what prose. In prose, you don't, sandhikaryam is not compulsory for padam. It is a vivaksha of the writer. It's the writer's interest, whether he or she wants to join the padam with sandhi or just write them pritak. In chanting, it is a different rule. Now, just a minute. Let us do this. Atra asti kharu Sanjay uvacha. Sanjayah uvacha. Atra Bhagavad Gitayam asti. Atra vayam kim tatra kim drushyate? Sanjaya uvacha. अत्र पुनः सन्धिकार्यं दृश्यते वा नैव दृश्यते. संजय उवाच इति दृश्यते खलु, तत्र विसर्गस्य लोपः भवति वा न वा? तत्र पुनः संजयुवाच इति न दृश्यते. न भवति, तथा एव अहं उक्तवती महोदय. इति योग्यमस्ति, परञ्च इति योग्यमस्ति महोदय. संजयोवाच योग्यं भविष्यति महोदय. संजय उवाच इति पदद्वयम् अस्ति. संजयः उवाच प्रथमम्, अनन्तरं तत्र सन्धिकार्यं भवति, विसर्ग सन्धिकार्यं भवति. संजय उवाच.
तत्र तदनन्तरं पुनः संजयुवाच इति न भवति. न भवति। संजय योग्यमपि न. अ प्लस उ कैन बिकम ओ. संजयोवाच इति अपि न भवितुमर्हति खलु. संजयोवाच इति न भवति. अतः तत्र नाम पुनः एकवारं सन्धिकार्यं न भवति. विसर्ग सन्धिः तादृशं नियमः अस्ति वा? लोपः भवति चेत् विसर्ग संदेह नियम. So I am coming to that. So these are two different words. These are two different words. So this is applicable. But now suppose, for example, we are doing, let us say we are doing Ram. And if we are deriving from Ram is the Pratipadikam, from here we are doing multiple steps. We are doing multiple steps to get Ram. In one of these intermediate steps, so the first thing is Rama adik su iti pratyaya asti. Then it becomes Rama plus sakarah plus ukarah. Ukarasya lopah bhavati. Rama adik sakarah. Atra sakarasya visargah bhavati. How does it become a visarga? Again, there is a sakarasya. Therefore, we get Rama. So my point here is, in one of these intermediate steps, so now here there are only 2 steps. In some of the words, there are 7 or 8 steps. In an intermediate step, if you are doing sandhi karyam, then in the next step also you can do sandhi karyam, because it is an intermediate step of, it is a derivation. It is not 2 different words. From a particular basic word, you are trying to derive the final word. In one of the intermediate steps, if you are doing a sandhi karyam, in the next step also you can do sandhi karyam. So this rule that you cannot do applies for 2 different words. So for example, like we just now saw, hare a. So this is one of the steps, hare a. So here it will become haraye only. It cannot be anything else. Here there cannot be a loop, because hari plus pratyaya. So these are the steps which are happening. One of the intermediate steps, one of the penultimate steps is hare, and therefore you are getting haraye. So this lope that we are saying cannot happen intermediate, because these are what they have given us over here. So for example, they have given go eshana. So this is an intermediate step of some such derivation, go eshana. Therefore this will become gaveshana. Iti mama matihi. But still, okay. So I'm only validating what you are saying, Geeta ji. So if it is one of the Mama Acharya vadati. I mean, like for us, for chatras, they can write the word followed by, I mean, like the word, we wrote a word and next word is followed by starting letter is swara. For example, na ichhati. I mean, like it is all for learners, starting basic chatra to, I mean, like still they are learning, they can write. The well-learned Samskrita, chatra Samskrita adhyapaka sarvada nechati eva lekhishyati khalu tatha eva yatra नयच्छति इति अपेक्षितम् अस्ति महोदय. नेच्छति इति एव अपेक्षितम् अस्ति. नेच्छति तदेव अहं वदामि महोदय. इदानीं in Sanskritam yatra the next word is followed by swaraha, definitely sandhi karyam karaniyam eva. I mean, like you cannot write prithak. So if they have written prithak, then definitely that too, especially in kavyani, shlokani, tatra tu, yadi they have written prithak, then there is already sandhi karyam done. You cannot do again sandhi karyam at all. Yes, what you are saying is correct.
So we are exactly, I am also saying the same thing. Bhranti bhavati, bhranti bhavati. So if you look at the Vidwans people, or if you look at the people who speak Sanskrit as a mother tongue, they will never say Bhranti bhavati. They will say they will always say Bhrantir bhavati. Sorry, I should say It's a Bhrantihi. Bhrantihi bhavati. You will, if you look at the people from Tirupati Vidyalaya, Rashtriya Sanskrit Samsthan Tirupati Vidyalaya, they will always say Bhrantir bhavati. Or you take any Vidwans, Yeah. they will always say Bhrantir bhavati, Bhramar Well-learned bhavati. people, yeah. They will never say well-learned people- Bhrantihi bhavati. But if I say as a fresh learner, if I say Bhrantihi bhavati, Yeah. that is accepted. But it should always be Yes. said Bhrantir bhavati. Sambhramar bhavati. वयं किमपि पञ्चतन्त्रकथायामपि पठामः खलु तत्रापि पृथक् एव ते दत्तवन्तः and because it is we are learning, that is why for that is panchatantra right? So no, I mean like that is a like a prose and we can write it prithak. No, it's not accepted in Sanskritam. Definitely in Sanskritam sandhi karyam karaniyam eva. Sandhikaryam karaniyam eva, parancha vikalp. Optional, Mahodaya. Optional. Vikalpena asti. I have one thought here. Yes. See why the learner and Vidwan, why it is the difference? Because the Sandhi definition itself says that only when two things come together, then we do it. Learner will speak slowly, right? So there is a gap. So there is a gap. But if he speaks slowly, if I say Bhrantihi bhavati, tatra if yada avasanam svikurmah, Bhrantihi bhavati, then he is correct. Then even the Vidwans will have to say Bhrantihi bhavati, because he's taking a gap in between. Learner will speak only. Yeah, so that is assuming that the learner is going slowly, but it may not always happen so. Learner can also say Bhrantihi bhavati. Quickly he can say that. Bhrantihi bhavati. तत्र संजयो वाच व्यासो वाच अपि साधु एव भविष्यति. तत्र महाभारते यदि वयं पठामः चेत् तत्र व्यासो वाच एव अस्ति. व्यासः उवाच नास्ति अथवा व्यासः उवाच नास्ति. महाभारतस्य मध्ये अपि यत्र भगवद्गीता पाठः भविष्यति तत्र संजयो वाच एव अस्ति. तत्र भवति एव. अत्र यथा महोदय said, Anil Mहोदय, Sandeep Mहोदय said, right? I mean like पृथक् वयं वदामः चेत् संजय उवाच इति श्रूयते. So I mean like if you are reading Vacha only you will hear. But writing is Sanjaya Uvacha only, Mहोदय. Yeah. So now if I am saying kaha artha, so this will become ko artha. को आम महोदय. तत्र कः अर्थः अस्ति तत्र सन्धि भविष्यति. तत्र विसर्गस्य लोपः भविष्यति. तत्र वृद्धिः भविष्यति. तदर्थमेव को अर्थः भविष्यति. It goes to 2 steps. Yeah, it goes 2 steps. So that is what is expected when we are speaking. And Sandhi is between 2 swaras or 2 varnas, as it is not between pada. It is not between pada. That is okay. Yeah. So if we are asking kaha prashnaha asti va, kopi prashnaha asti va, कोऽपि प्रश्नः अस्ति वा, कापि शंका अस्ति वा, कापि शंका तु अस्ति, कोऽपि प्रश्नः अस्ति वा, कोऽपि संभ्रमः अस्ति वा. So there कोऽपि प्रश्नः अस्ति वा इति योग्यमस्ति. कोऽपि, so that is expected. कोऽपि प्रश्नः अस्ति वा, कोऽपि प्रश्नः अस्ति वा. ध्वनिः श्रूयते वा अत्र? श्रूयते वा?
Mahoday. Mahodaya, sure. Tari, so that is expected. Kopi prashnah it is kah api prashnah kah api prashnah asti va iti Asamyak bhavishyati. iti samyak nasti. Kopi iti eva samyak. That is also two step. That is also Visargasya two lopa bhavishyati. Ka api ko vriddhi bhavishyati. Kopi bhavishyati tatra. So eventually you are expected to say kopi prashnah asti va. Whether you say kah api prashnah asti va, it might get accepted because you might be a beginner or but kopi prashnah asti va is expected. Similarly, bhranti asti va, sambhramar, all that is expected, and you will see being used very regularly as a matter of fluency. They are using it. Mahoday, I mean, like the discussion started for Gaveshana. Go Eshana, Gaveshana. Tatra. I mean, like, let's go back to the slide, Mahoday. Yeah, so obviously this is an intermediate step. Go Eshana is an intermediate step to get Gaveshana. Mahoday. किं द्रष्टुं शक्यते वा भवद्भिः? महोदय, परन्तु अहं तथा न चिन्तयामि महोदय. गो एषणा इत्युक्ते it's only गोः एषणा, that's all. You cannot say it as a गवेषणा. Exactly, ma'am. That's exactly what I'm saying. You goho eshana yada, but we don't know whether it is goho eshana. We don't know whether it is goho eshana. It could be an intermediate step of some other derivation. Go eshana. No, Mahodaya. If you give me the sentence, then I'll say it's a goho eshana. Still, if it is written like go eshana, then it is not gaveshana at all, Mahodaya. Okay, so can we say this go eshana? Goho eshana. Yeah, Mahodaya, that is what in the middle of some shloka there must be go eshana shabda. Go eshana two prithak shabdaha tatra asti. Santi staha. Okay. Now let me do this. What if I do this? Bhago eshana. What will happen now? Bhagaveshana, will it be Bhagaveshana or it will be Bhagoeshana? So all I'm saying is this, they have given this to us as an example, Goeshana. It could be an intermediate step of a particular derivation. We have to find out what it is. It could, for all you know, it could be Gohoeshana also. We don't know. We have to check that. So that's what I was discussing. It could be Gohoeshana. So if it is Goeshana, it has to be Gaveshana. If Go is part of that word, Goeshana, it will always be Gaveshana. It can never be separate, Goeshana. If it is like Hare A, if it is part of Hare A, you can never say Hare A. You have to say Hare A. Mahodaya, that is what I'm telling Mahodaya. If it is, Gaveshana, they would have never given you Goeshana in a sentence for sure, 100% sure. And I can give it to you in writing. If it is Gaveshana, then they never give it as a Goeshana in a sentence for sure. Oh, yeah, okay, agreed. Fine, fair enough. Then how can you say, sir, again, Goeshana, Gaveshana? You cannot say at all. It must be Gohoeshana only. Otherwise, definitely they would have given it directly Gaveshana. So you are saying this is Gohoeshana only? Only. Okay, let me ask my Acharya and I will come back. And even I will ask my Acharya Mahodaya. Okay, fair enough, not a problem. So Gohoeshana is the किं वदामः गृह कार्यं for all of us. Gohoeshana. सर्वे अन्वेषणं कुर्वन्तु. समाधानस्य अन्वेषणं कुर्वन्तु. उत्तरस्य अन्वेषणं कुर्वन्तु. If it is possible, can you give the word where you found in any sentence or in any shloka, padyani? Where you found it? Can you please send it? I'll put it on the group where I found it. Super. Thank you, Mahodaya.
Yeah, but you know, we need to have such kind of discussions. Only then will our concepts get more refined. You know, so it should be a two-way street. So the more we have, it could be a doubt. It could be sometimes it could be an irrational doubt. But if once we go through that, only then can the concept get more refined. Is my opinion. So one thing, Mahodaya, atra, yeah. wherever Sandhi is there, it is not necessary that the previous Purva, whatever is there before and wherever we are splitting, both of them need to have a separate meaning for the words themselves. Is that a requirement? Because it is between two varnas. Varna madhya eva bhavishyati. Tadartham, there is Two no varnas have two words. padani, Mahodaya. Yeah, two varnas, that is correct. But if they are different part of two words. different padas, then it Yes. is then it is vikalpena. Then you have an option. But if it is part of the same word as a part of derivation, then the sandhi karyam is not optional. It is compulsory. You have there it is compulsory. There is no vikalpa. You have to. Yeah. Yeah. Correct. But tasmai astu, there is a vikalpa. Tasmai There is a vikalpa. astu. There is vikalpa. There you can choose to do it. You cannot. I mean, you can choose to not Just do it. you gave the example of Hara A. There is no vikalpa there. You can't say Hari A and all that. It has to be Hara A. But in between Bhrantir Bhavatu, Bhrantihi Bhavatu, there is a vikalpa. Okay. There is a vikalpa, but Bhrantir Bhavatu is expected. That's what I'm saying. Because you are not swikaring, you are not accepting any gap between Bhrantihi and Bhavati. Bhrantir Bhavati. Bhrantihi Bhavati. You are saying it continuously, right? So it is expected. As per the niyam, you have to say Bhrantir Bhavati. Tadeva aham vadami, Mahodaya. Sandhi karaniyam eva. Sandhihi karaniyaha eva. Sandhi karaniyaha eva. Because you are speaking continuously. You are not accepting a gap over there. So you are fulfilling that rule that there is samhita asti, tatra samipyam asti, ardha matra avkasham api asti. Atah sandhi karaniyaha eva, kartavyaha eva. So that is expected. Bhrantir bhavati. Mahoday, so go and Eshana is similar to Hara plus A. That is what Yeah, exactly. Yes. Exactly. That is actually the conclusion that we are coming to. Yes. Yeah. Separate, it doesn't make sense. Separate, it doesn't make sense. Very true. Astu tari yantavantate agrime varge purvarupa sandhi asti. Anantaram केचन अंशाः अवशिष्टाः तानपि स्वीकृत्य पाठ्यक्रमस्य तु भवति एव अग्रे यदा शानच् प्रत्ययः नाम पठितुम् इच्छामः शानच् शत्रु अनन्तरम् इतोपि केचन सन्ति अंशाः पठामः वृद्धिसन्धि अस्ति महोदय वृद्धिसन्धि अपि अस्ति वृद्धिः अपि अवशिष्टः वृद्धिसन्धिः अपि अवशिष्टः अनन्तरं वृद्धि अनन्तरं पूर्वरूपसन्धि विसर्ग संधि अस्ति वा नास्ति अहं पश्यामि परञ्च वयं कर्तुं शक्नुमः अस्माकं समीपे समयः अस्ति नाम यदा परीक्षा जानेवारी मासे अस्ति तर्हि अधुना किं मास चतुष्टयम् अस्ति अस्माकं हस्ते अतः कर्तुं शक्यते अस्माभिः अस्तु तर्हि समापयामः अस्ति वा कोऽपि प्रश्नः अस्ति एकः वस्तुतः आसीत् पदच्छेद आसीत् वस्तुतः अनुच्छेदः पैराग्राफ इति परञ्च अधुना समयः नास्ति प्रेषयतु महोदय प्रेषयिष्यामि इन्दिरा महोदया सूचितवती सा न आगन्तुं शक्नोति स्वास्थ्यकारणात् तर्हि सार्ध-षड् तस्य अपेक्षया 6 तः 8 पर्यन्तं स्वीकुर्मः वा कक्षा अग्रिमे सप्ताहात् परं स्वप्ना महोदय Can we do it 6 to 8:30 instead of 6:30 to 8? 6 to 8. 6 to 8. I'm sorry. Instead of 6:30 to 8. Lakshmi Mahodaya, is it okay? No, sir. No, Mahoday. कष्टमस्ति वा?
यदि मम पुत्र्याः कालेज् आरम्भं भवति तदा बहु कष्टं भवति अधुना till college starts we can okay, so at least it is a few months away. yeah hopefully I mean corona कारणेन अस्तु अस्तु तर्हि तावत् पर्यन्तं स्वीकुर्मः यदा महाविद्यालय आरप्स्यते तदा पुनः परिवर्तनं करिष्यामः अस्तु तर्हि अग्रिमे शुक्रवासरे 6 वादने मिलामः 6 वादने निश्चयेन अस्तु समापयामः शान्तिमन्त्रेण सर्वे भवन्तु सुखिनः सर्वे सन्तु निरामयाः सर्वे भद्राणि पश्यन्तु मा कश्चित् दुःखभाग् भवेत् ओम शांति शांति शान्तिः हरि ओम श्री गुरुभ्यो नमः हरि ओम अस्तु तर्हि मिलामः धन्यवादः सर्वेभ्यः धन्यवादः महोदय धन्यवादः महोदय धन्यवादः धन्यवादः महोदय धन्यवादः